गुणस्तोकं सदुल्लङ्घ्य तद्बहुत्वकथास्तुतिः आनन्त्यात्ते गुणा वक्तुम शक्यास्त्वयि सा कथम् तथापि ते मुनीन्द्रस्य यतो नामापि कीर्तितम् पुनाति पुण्यकीर्तेर्नस्ततो ब्रूयाम किञ्चन लक्ष्मी विभव सर्वस्वं मुमुक्षुश्चक्रलाञ्छनम् साम्राज्यं सार्वभौमं ते जरतॄणामिवाभवत् तव रूपस्य सौन्दर्यं दृष्ट्वा तृप्तिमनापिवान् व्यक्षशक्रसहस्राक्षो बभूव बहुविस्मयः मोहरूपो रिपुपापः कषाय भटसाधनः दृष्टिसम्पदुपेक्षास्त्रैस्त्वया धीर पराजितः कन्दर्पस्योद्धरो दर्पस्त्रैलोक्य विजयार्जितः रेपलयामास तं धीरे त्वयि प्रतिहतोदयः आयत्यां च तदात्वे च दुःखयोनिर्दुरुत्तरा तृष्णा नदी त्वयोत्तीर्णा विद्या नावा विविक्तया अन्तःक्रन्दको नॄणां जन्मज्वरसखा सदा त्वमान्तकान्तकं प्राप्य व्यावृत्तः कामकारतः भूषावेशायुधत्यागी विद्यादमदया परम् रूपमेव तवाचष्टे धीरदोषविनिग्रहम् समन्ततोऽङ्गभासां ते परिवेशेण भूयसा तमोबाह्यमपाकीर्ण मध्यात्मध्यानतेजसा सर्वज्ञज्योतिषोद्भूतस्तावको महिमोदयः कं न कुर्यात् प्रणम्रं ते सत्त्वं नाथ सचेतनम् तव वागमृतं श्रीमत् सर्वभाषास्वभावकम् प्रीणयत्यमृतं यद्वत् प्राणिनो व्यापि संसदि अनेकान्तात्मदृष्टिस्ते सति शून्यो विपर्ययः ततः सर्वं मृषोक्तं स्यात् तदयुक्तं स्वघाततः ये परस्खलितोन्निद्राः स्वदोषे बलिनिमीलिनः तपस्विनस्ते किं कुर्युरपात्रं त्वन्मतश्रियः ते तं स्वघातिनं दोषं शमीकर्तुमनीश्वराः तद्विषः स्वनो बालास्तत्त्वा वक्तव्यतां श्रिताः सदेकनित्यवक्तव्यस्तद्विपक्षाश्च येनयाः सर्वथेति प्रदुष्यन्ति पुष्यन्ति स्यादितीहते सर्वथा नियमत्यागी यथा दृष्टमपेक्षक स्याच्छब्दस्तावके न्याये नान्येषामात्मविद्विषाम् अनेकान्तोपनेप्यनेकान्त प्रमाणनय साधन अनेकान्त प्रमाणात्ते तदेकान्तोऽर्पितान्नयात् इति निरुपम युक्तिशासन प्रेरित योग गुणानुशासन अरजिन दमतीर्थनायकस्त्वमिव सतां प्रतिबोधनायकः मतिगुण विभुवानुरूपतस्त्वयि वर्धागम दृष्टिरूपतः गुणकृशमपि किञ्चनोदितम् मम भवता दुरितासनोदितम् अरनाथ भगवान की जय।